भूमिं विश्वतो विश्वा तद्दशाङ्गुलं पुरुषवेदेदं सर्वं यत्भूतं यच्च भव्यं यदन्येनाविरोहति एतावानस्य महिमा अतोऽध्यायाविष्टपुरुषः आदोऽस्य विश्वाभूतानि विवादस्यामृतमिति ततो विश्वं व्यग्रामते शनशने अभि तस्मात् विराजजायत विराजो स जातो अध्यरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमधन्वत वसन्तो अस्याशीताज्यम् ग्रीष्मयिद्मशरत्तमिः शब्दास्यासन्वरितयः त्रिशब्दसमिधकृताः देवायज्ञं तन्वाः अबध्नन् पुरुषं भसम् तैयज्ञं बर्हिः प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त आद्यारुषयश्च ये तस्मात् यज्ञात् सर्वभूतः सम्प्रदं प्रषदाज्ञं पशुगस्तागच्छग्ने वायव्यारे आरण्यान्धायः तस्मात् यज्ञात् सर्वभूतः पृषः समाधिजज्ञे